श्रीमृत्युञ्जयस्तोत्रम् रत्नसानुसरासनम् व्रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयम् त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितम् भाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकलेवरम् भवनाशिनम् भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिशिरोरुहम् देवसिद्धतरङ्गिणीकरसिक्तशीतजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलम् वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवम् भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपम् समनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसखम् भगाक्षिहरम् भुजङ्गविभूषणम् शैलराजसुता परिष्कृतचारुवामकलेवरम् छेडनीलगलम् परस्वधारिणम् मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम् भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशिनम् त्रिगुणात्मकम् त्रिविलोचनम् भुक्तिमुक्तिफलप्रदम् निखिलाघसङ्घनिवर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चताम् निधिमक्षयम् हरिदम्बरम् सर्वभूतपतिम् परात्परमप्रमेयमनूपमम् भूमिवारिन भोहुतासन सोमपालितस्वाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधाजिनम् पुनरेव पालन तत्परम् संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशम् गणनाथयूथसमावृतम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः रुद्रम् पशुपतिम् स्थाणुम् नीलकण्ठमुमापतिम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति कालकण्ठम् कलामूर्तिम् कालाग्निम् कालनाशनम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति नीलकण्ठम् विरूपाक्षम् निर्मलम् निरुपद्रवम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति वामदेवम् महादेवम्
लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेश मृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्त मक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति जय जय श्री पद्मपुराणान्तर्गत उत्तरखण्डे श्रीमृत्युञ्जयस्तोत्रं शिवार्पणमस्तु।